ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः रसराजप्रभोः अनुकम्पया विभोर्वात्सल्येन अद्य पुनरेकवारं श्रावणमासे शुक्लपक्षे चतुर्थ्यां चन्द्रवासरे एतदनुसारं जुलै मासस्य 28तमे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकं मङ्गलमयीं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः कथयन्ति यदत्र भवद्भिः किं कर्तव्यं, कः उपक्रमः, का च यात्रा, अध्यात्ममार्गे का च अस्माकं प्रवृत्तिः। तर्हि एतस्मिन् विषये उक्तं घटाकाशं महाकाश इवात्मानं परात्मनि विलाप्याखण्डभावेन तूष्णीं भव सदा मुने। मुने इति सम्बोधनेन दायित्वं श्रोतॄणां वृद्धिं गच्छति। श्रवणभक्तिः सरला तु वर्तते, किन्तु तत्रापि दायित्वम् अधिकमस्ति। तर्हि यावत्कालपर्यन्तम् एतस्मिन् देहे स्थितः जीवः संसारेण सह बद्धः अस्ति, तावत्कालपर्यन्तं घटाकाशम् एकस्मिन् विषये तत्रापि लौकिकविषये यावत्कालपर्यन्तं मनस्थितिः संलग्ना भवति तावत्कालपर्यन्तं तस्य संज्ञा वर्तते घटाकाशरूपेण। किन्तु यदा सांसारिकी वृत्ति पूर्णा भवति, आध्यात्मिकी वृत्तिर्भवति, उन्नतिः भवति, प्रगतिः भवति, अध्यात्ममार्गे सः विस्तृतं विचारयति।
तदा महाकाशं भवति। यावत्कालपर्यन्तं मम कुटुम्बम् एव मम वसुधा अस्ति एवं प्रकारेण विचारयति तावत्कालपर्यन्तं घटाकाशम्। किन्तु इयं सम्पूर्णा वसुधा मम कुटुम्बमस्ति इति महाकाशम्। अत एव उक्तम् अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। उपनिषत्सु इदं प्रोक्तं वर्तते। तर्हि अत्रापि भगवत्पादाः कथयन्ति जीवात्मनः स्थितिः यावत्कालपर्यन्तं परमात्मनि न भवति, व्यष्टेः भावं त्यक्त्वा यावत्कालपर्यन्तं समष्टेः भावः न भवति तावत्कालपर्यन्तं घटाकाशम्। किन्तु यदा मनुष्यः उदात्तः भवति, पुराणेषु शास्त्रेषु यथा यथा मानवस्य औदार्यं दर्शितं वर्तते तादृशम् औदार्यं यावत्कालपर्यन्तं जीवने नागच्छति तावत्कालपर्यन्तं घटाकाशं भगवत्पादाः कथयन्ति। यावत्कालपर्यन्तं संकुचिता वृत्तिः अस्ति तावत्कालपर्यन्तं घटाकाशम्। मृदा विनिर्मितः एकः घटः वर्तते, तस्मिन् घटे जलं नास्ति, किन्तु तस्मिन् जले आकाशम् अस्ति। किन्तु यदा सः घटः भग्नः भवति तदा घटे स्थितम् आकाशं महाकाशं भवति, अर्थात् विस्तृते आकाशमण्डले तद्विलीनं भवति। अतः अत्र उक्तम् इवात्मानं परात्मनि इव तुल्यता योगे इदम् अव्ययपदं वर्तते। सादृश्यं यदा दर्शनीयम् अस्ति, यथा घटे स्थितम् आकाशं महाकाशे विलीनं भवति तद्वत् तथा तेन प्रकारेण यत् तव जीवतत्वं वर्तते तज्जीवतत्वमपि परमात्मनि यदा लीनं भवति संलग्नं भवति चेत् घटाकाशात् महाकाशं प्रति त्वदीयापि यात्रा निश्चयेन भविष्यति। विलाप्याखण्डभावेन तूष्णीं भव सदा मुने। मौनेन चिंतनेन मननेन त्वया काचिद् अनुभूतिः कर्तव्या वर्तते। मनन शब्दः अपि तादृशः वर्तते यः शब्दः मनसः विनिर्गतः स्यात्। अस्माभिः कतिपय शब्दानां चर्चा कृता आसीत्। मनः, मौनं, मुनिः, मंत्रः, तद्वद् मननं। तादृशं चिंतनं यस्मिन् चिंतने मनसः आवश्यकता न भवति। मननम् अर्थात् मनः न इति मननम्। मनसः या भूमिका वर्तते, मनसः यत् कार्यमस्ति, मनसः यत् चाञ्चल्यम् अस्ति, मनसः या अस्थिरता अस्ति, एतत् सर्वं यदा मनः त्यजति तदा या स्थितिः आगच्छति सा एका उत्तमा स्थितिः वर्तते। देहोऽयं पञ्चभौतिकः एवं प्रकारेण शास्त्रेषु बहुधा निगदितं वर्तते। पंचमहाभूतेभ्यः एतस्य शरीरस्य निर्माणं जातमस्ति। किन्तु भौतिकदृष्ट्या, व्यावहारिकदृष्ट्या, कौटुम्बिकदृष्ट्या, पारिवारिकदृष्ट्या यावत् कालपर्यन्तं मनुष्यः विचारं करोति तावत् कालपर्यन्तं घटाकाशम्। किन्तु यदा एतद् भौतिकशरीरम् एव सर्वस्वं नास्ति, देहाध्यासेन यदा मनुष्यः मुक्तः भवति तस्मिन् समये मनुष्यः महाकाशं प्रविशति। अर्थात्
देहोयं पांचभौतिकः इदं स्थूलं शरीरं मनुष्यः शरीरस्य विषये यावत् कालपर्यन्तं विचारं करोति वा मनुष्याय यदि तथा कथ्यते यत् शरीरविषये त्वया विचारः कर्तव्यः अस्ति चेत् मनुष्यः प्रायः स्थूलशरीरस्य एव विचारं करोति, न तु सूक्ष्मशरीरस्य न तु कारणशरीरस्य। एतस्य एकः अर्थः भवति मनुष्यः घटाकाशं विचारयति किन्तु घटः अपि बहु लघु अस्ति, स्वल्पः अस्ति। घटनिर्माणं कर्तव्यमस्ति चेत् घटः अपि बृहद् भवतु, विस्तृतः भवतु, विशालः भवतु, यस्मात् घटात् बहवः जलपानं कर्तुं प्रभवन्ति शक्नुवन्ति, तादृशः घटः यदि निर्मितः चेदपि उत्तमम्। किन्तु घटः अपि लघु अस्ति। तद्वद् मनुष्यः केवलं स्थूलशरीरविषये एव चिन्तयति चेत् तस्य घटाकाशमपि बहु लघु अस्ति, किन्तु लक्ष्यमस्ति महाकाशम्। तर्हि घटाकाशं महाकाशे इवात्मानं परात्मनि, अत्र द्वावपि पाठौ कदाचित् भवितुम् अर्हतः। एकः पाठः अस्ति महाकाशः, द्वितीयः पाठः अस्ति महाकाशे वा महाकाशम्। तर्हि यथा आत्मनि परमात्मा स्थिरः भवति तदानीं यत् शरीरं घटाकाशरूपेण वर्तते तद् महाकाशरूपेण विस्तृतं भवति। येषां भक्तानाम् अस्माभिः स्मरणं क्रियते, यथा श्रीमद्भागवत महापुराणे पंचमस्कन्धे ऋषभदेवस्य 100 पुत्राः आसन्, किन्तु तेषु 100 पुत्रेषु 9 पुत्राः योगीश्वराः समभवन्। तर्हि अन्येषां पुत्राणां कृते घटाकाशमेव आसीत्, किन्तु एतेषां 9 पुत्राणां विषये यदि कथनीयमस्ति चेत् ते घटाकाशात् महाकाशं प्रविष्टाः। तद्वत् दक्षस्यापि बहवः पुत्राः आसन्, किन्तु देवर्षि नारदस्य उपदेशेन तैः सर्वैः अपि संसारः त्यक्तः, अध्यात्ममार्गे प्रवृत्ताः समभवन् इति कृत्वा यथा नवयोगीश्वराः सन्ति, कविर्हरिरन्तरिक्ष प्रबुद्धः पिप्पलायनः आविर्होत्रोऽथ द्रुमिलश्चमसः करभाजनः, तर्हि एते नवयोगीश्वराः यथा घटाकाशं त्यक्त्वा मठाकाशं वा महाकाशं प्रविष्टाः, तद्वत् संकुचितवृत्तिः यस्मिन् नास्ति, उदात्तभावः वर्तते, समष्टेः विचारं करोति, अध्यात्ममार्गे प्रवृत्तः भवति, बहु उदात्तं विचारयति, औदार्येण जीवति, एकेन समूहेन सह यस्य सम्बन्धः नास्ति अपितु सर्वैः सह यस्य सम्बन्धः वर्तते, सर्वेषु भूतेषु परमात्मानं पश्यति, तस्य अर्थः भवति घटाकाशस्य कालः पूर्णः, इदानीं महाकाशे अयं जनः प्रवृत्तः वर्तते, प्रविष्टः अस्ति। एवं प्रकारेण तत्र एकं महत्वपूर्णं कार्यं वर्तते, दायित्वं वर्तते मौनस्यापि। यदि मनुष्यः मौनी भवति, एवं च अखण्डभावेन मौनेन तिष्ठति चेदपि इयम् एका दशा, इयम् एका स्थितिः कालान्तरेण सः प्राप्नोति। अत्र भगवत्पादैः अपि तथैव प्रोक्तं वर्तते यत् इव इति उपमया, अत्र एका उपमा प्रदत्ता वर्तते, किन्तु तया उपमयात् इदम् उक्तं वर्तते, इदं प्रोक्तं वर्तते, घटाकाशं महाकाशे। तर्हि कया रीत्या? तर्हि इदम् एकं दृश्यं द्रष्टुं शक्यते, यदेकः घटः अस्ति, घटे जलं नास्ति, घटे आकाशतत्त्वमस्ति, तर्हि घटः दृश्यते, नेत्रयोः विषयः अस्ति। यद् घटः अस्ति, घटे जलं नास्ति, घटे आकाशतत्त्वमस्ति, किन्तु कदाचित् दण्डेन यदा घटः भग्नः तर्हि तस्मिन् घटे यद् आकाशमासीत् तद् आकाशम् इदानीं महाकाशे विलीनं जातम्, दृश्यः विषयः। तद्वत्
अत्र पुनः भगवत्पादाः कथयन्ति कश्चिदेकः जीवात्मा अपि परमात्मनि यदा विलीनः भवति तस्य परमात्मनः अनुभूतिं कर्तुं शक्नोति एवं च करोति। तस्य एकः अर्थः भवति सः घटाकाशात् महाकाशं प्रविष्टः। तत्र एकं योगदानं वर्तते मौनस्य, अखण्डभावेन धृतस्य मौनस्य। अतः अस्माकं शास्त्रेषु अन्यासु संस्कृतिषु वैदेशिकपरम्परायाम् अस्माभिः मौन विषये किमपि न श्रुतं यद् मौनस्य महिमा केनचित् गीतः स्यात्। भारतस्य इदम् एकं दार्शनिकं तत्त्वं वर्तते यदत्र गुरवः मौनेनापि पाठयन्ति इति अस्माकं परम्परायां पुनश्च आदिगुरु शङ्कराचार्याणां परम्परायाम् अस्माभिः श्रुतं वर्तते। वृक्षं वटतरोर्मूले वृद्धाः शिष्या गुरोर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः। तर्हि तादृशाः शिष्याः सन्ति ये शिष्याः गुरोः मौनात् अपि पठन्ति। एवं च तादृशाः शिष्याः भवन्ति ये शिष्याः गुरोः भाषणात् व्याख्यानात् प्रवचनात् अपि न पठन्ति। तर्हि इयम् एका परम्परा वर्तते यत्र मौनस्य महिमा गीतः वर्तते। तर्हि मौनं ज्ञानं जनयति, मौने तादृशी शक्तिरस्ति। शास्त्राणि पठित्वा पठित्वा प्रवचनानि श्रुत्वा श्रुत्वा ज्ञानं भवितुमर्हति, किन्तु यदि मनुष्यः दीर्घकालं यावत् आदर्शमौनं स्थापयति चेत् ज्ञानं तु अन्तर्जगति निहितं वर्तते, तद्ज्ञानं बहिरायाति। एवं प्रकारेण अत्र घटाकाशं महाकाश इवात्मानं परात्मनि विलाप्याखण्डभावेन तूष्णीं भव सदा मुने। हे मुने सदा तूष्णीं भव। यदि त्वं वक्ष्यसि भाषणं विधास्यति कश्चित् जनः चेत् कदाचित् विविधाः प्रश्नाः भविष्यन्ति। तव भाषणेन तव प्रवचनेन कदाचित् सर्वेपि ज्ञानिनः न भविष्यन्ति, केषुचित् जनेषु संशयोत्पत्तिर्भविष्यति। किन्तु यदि मौनेन स्थीयते चेत् प्रत्येकं जनः मौनेन मौनेन किमपि ज्ञातुं शिक्षितुं शक्नोति। किन्तु यदि तद् मौनम् आदर्शमौनम् अस्ति चेत् एवं च अखण्डभावेन अस्ति चेत् एकस्मिन् समये अस्ति चेत् नित्यं नैरन्तर्येण तद् मौनम् अस्ति चेत् अत्रापि सदा इति अव्ययपदस्य प्रयोगः कृतः वर्तते। एतस्य एकः अर्थः भवति मनुष्यः यदा रात्रौ स्वपिति तस्मिन् समये तु मौनं धारयति। यदि सः निद्रायां न प्रलपति चेत् यः प्रलपति सोऽपि प्रतिदिनं न प्रलपति, अतः तस्यापि मौनं तु भवति। किन्तु तद् मौनं तु मनुष्यः न आचरति, अपि तु स्वतः भवति निद्रायाम् अस्ति इति कृत्वा। किन्तु जागृतावस्थायां कस्मिंश्चित् एकस्मिन् समये नैरन्तर्येण सातत्येन आदर्शभावेन मौनं धारयति चेत् तस्यापि एकः महिमा वर्तते, तेनापि ज्ञानं भवितुमर्हति। भारतीयपरम्परायां बहवः महापुरुषाः तादृशाः सन्ति यैः महापुरुषैः कस्मिंश्चित् एकस्मिन् विशिष्टे स्थाने स्थित्वा जनसम्पर्कं त्यक्त्वा आदर्शभावेन यदा मौनं धारितं मौनं धृतं तदा ते ज्ञानिनः समभवन्। इयं परम्परा वर्तते, अस्माभिस्तु श्रुतं। बहवः तादृशाः महापुरुषाः सन्ति। स्वामी शरणानन्दजी महाराजाः तेषु अन्यतमाः, यैः एकवर्षं यावत् आदर्शं मौनं धृतं धारितं, तदनन्तरं च ते
ज्ञानसम्पन्नाः स्वत एव ज्ञानसम्पन्नाः समभवन्। कारणं सर्वम् आभ्यन्तरजगति निहितं वर्तते। यस्मिन् रचः सामजजुर्मुखिजस्मिन् सर्वेपि वेदाः अस्मासु निहिताः प्रसुप्तावस्थायां सन्ति। तेषां जागरणम् एव गुरोः कार्यम्, आत्मनः कार्यं, जीवात्मनः कार्यं। मौनेन तादृशं किमपि भवति इति कृत्वा भगवद्गीतायामपि भगवता किम् उक्तं? मौनं चैवास्मि गुह्यानां भवतु वादः प्रवदतामहम् एतदपि उक्तं वर्तते। किन्तु गुह्यातिगुह्यं ज्ञानं प्राप्तव्यमस्ति चेत् अहं मौनम् अस्मि। स्वयं भगवान् कथयति मौनं विभूतिः। मौनं चैवास्मि गुह्यानां गुप्तज्ञानानां गुप्तरहस्यानाम् अहं मौनमस्मि इति भगवान् कथयति। अतः मौनस्यापि एकं महत्त्वं वर्तते, किन्तु तत्र सातत्यम् आवश्यकम्। अस्माभिः विचारः कर्तव्यः यत् जाग्रतावस्थायाम् अस्माकं कियान् कालः भाषणेन गच्छति, कियान् कालः मौनेन गच्छति। तर्हि अत्र पुनः भगवत्पादैः इदं प्रोक्तं वर्तते यत् मनसः शान्तिः, बुद्ध्याः शान्तिः, द्यौः शान्तिरन्तरिक्षगुः शान्तिः इति तु अस्माभिः उच्यते। तत्र सर्वत्र शान्तिः तदा भविष्यति यदा तव जिह्वा स्थिरा भविष्यति। अर्थात् यावन्तः मनुष्याः भूतले सन्ति ते सर्वेपि मनुष्याः यदि विचारयेयुः यद् अद्य न प्रतिदिनम् अस्माभिः एतस्मिन् समये सर्वैः अपि मौनं धर्तव्यं। विचारयन्तु, निर्णयः कर्तव्यः। भवतु सर्वेषामपि एकमतं न भविष्यति, किन्तु तथापि अस्माभिः कल्पना क्रियते। इयम् एका उत्तमा कल्पना अस्ति। सा कल्पना का वर्तते? तर्हि मनुष्यः विचारयति यत् प्रतिदिनं समयः निर्धारितः अस्ति। तस्मिन् समये भूम्यां पृथिव्यां यावन्तः जनाः सन्ति ते सर्वेपि मौनिनः भवन्ति चेत् किं भविष्यति? कल्पनां कुर्वन्तु। प्रातःकाले किमर्थम् अस्माभिः बहु आनन्दस्य अनुभवः क्रियते? वयम् आनन्दम् अनुभवामः प्रातः। कारणं भूम्यां बहवः जनाः तादृशाः सन्ति ये सुप्ताः सन्ति, अतः कोलाहलः नास्ति, वातावरणं शान्तम् अस्ति। किमर्थं? जनानां जागरणान्ते पुनः तस्य जनस्य ध्वनिः। यदि यन्त्राणां प्रयोगं करोति चेत् यन्त्राणां ध्वनिः, पुनः यानानां प्रयोगं करोति चेत् यानानां ध्वनिः, वार्तालापः भवति चेत् तस्य एकः ध्वनिः। स्वयं वदति, यन्त्रं वदति, यानं वदति, न किमपि वदति चेदपि तेन प्रकारेण चलित्वा गच्छति यत्र चलनेपि ध्वनिः। तर्हि एवं प्रकारेण विविधानां ध्वनीनां रवाणाम् अस्माभिः विचारः क्रियते चेत् ज्ञातुं शक्यते यदत्र ध्वनिः। वर्तमानकाले तु अस्माभिः केवलं वायोः एकः ध्वनिः अस्ति, वायुः प्रवहति तस्य एकः ध्वनिः अस्ति। मनुष्यः एकः किमपि न वदति। एकवारं विचारितं समग्रेण भारतदेशेन विचारः कृतः यद् वयं मध्याह्ने 12वादनात् 12:30 यावत् वा सायं 7वादनात् 7:30 वा 8वादनं यावत् वयं किमपि न वक्ष्यामः, कोऽपि किमपि न वदिष्यति। विचारयन्तु तस्मिन् समये अपि कीदृशी स्थितिः स्यात् वातावरणस्य, आभ्यन्तरजगतः कीदृशी स्थितिः स्यात्। उत्तमा इयमेका स्थितिः आगच्छति। रात्रौ सर्वे सुप्ताः सन्ति, प्रातः विलम्बेन जागरणमस्ति इति कृत्वा प्रातःकालीनं वातावरणं शान्तिपूर्णम् अस्माभिः अनुभूयते। रवः नास्ति, ध्वनिः नास्ति, कोलाहलः नास्ति, वार्तालापः नास्ति, संवादः नास्ति, किमपि नास्ति। पुनश्च यानानि निर्गच्छन्ति चेत् पुनः यानः अपि मार्गं प्राप्तुं पुनः तत्र अन्यं ध्वनिं करोति। तर्हि एवं प्रकारेण एकः कोलाहलः भवति।
ध्वनिना पर्यावरणमपि दूषितं मलिनं भवति। विचारयन्तु, एकस्मिन् समये सर्वेपि मनुष्याः सहैव वदन्ति, यत्किमपि वदन्ति चेत् कोलाहलः अस्ति, किन्तु सर्वेपि पक्षिणः सर्वेपि खगाः एकस्मिन् समये वदन्ति चेत् कलरवः अस्ति। मनुष्याः वदन्ति चेत् कलिरवः, कलिकाले रवः एकः घर्षणात्मकः कलहात्मकः, किन्तु खगाः वदन्ति चेत् कलरवः, मनुष्यः वदति चेत् कलिरवः। भेदः वर्तते, भिन्नता अस्ति। खगाः वदन्ति चेत् तत्रापि सङ्गीतं भवति, मनुष्यः वदति चेत् अन्यः कश्चित् विचारयति, इदानीम् अयं मौनं धृत्वा तिष्ठेत् चेत् वरम्। तादृशं वदन्ति प्रायः जनाः। शास्त्रेषु उक्तं वर्तते, संगच्छध्वं संवदध्वं संवो मनांसि जानताम्। अत्रापि संवदध्वम् इति उक्तमस्ति। यदि अस्माभिः वक्तव्यमस्ति चेत् शास्त्रानुकूलं किमपि वक्तव्यं वर्तते, संवादपूर्णं किमपि वक्तव्यमस्ति। विवादपूर्वकं तर्कपूर्वकं कोलाहलपूर्वकम् ऊहापोह विषये एवं च स्वमतस्थापनाय एव वक्तव्यमिति न। प्रायः न्यूनाः जनाः एव वदन्ति, अन्ये तु जल्पन्ति। अस्माभिः विचारः कर्तव्यः, यद् मम गणना यदा यदा अहं वदामि तदा तदा अहं वास्तविकरूपेण वदामि वा जल्पामि। तर्हि अत्र भगवत्पादैः उक्तं यद् घटाकाशात् महाकाशं प्रति तव यात्रा, असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय, तद्वत् घटाकाशात् महाकाशं गमय। एवं प्रकारेणापि वक्तुं शक्यते। मनुष्यः यदि इत्थं विचारयति चेदपि भवितुमर्हति। किं भवितुमर्हति? यत् घटाकाशं महाकाशे पश्यात्मानं वा इवात्मानं परात्मनि विलाप्याखण्डभावेन, अत्र अखण्डभावेन अखण्डतैलधारया यथा। तर्हि अध्यात्ममार्गे भवतु यः कोऽपि विषयः अस्ति, एकं मौनं तु अत्र उपलक्षणवृत्त्या प्रदत्तं वर्तते। इदम् एकम् उपलक्षणमस्ति यद् मौनं धर्तव्यं, नान्यथा साधना कर्तव्या, उपासना कर्तव्या, व्रतं कर्तव्यं, जपः कर्तव्यः, दानं दातव्यं, यत् किमपि क्रियते अखण्डभावेन अर्थात् सातत्येन भवति चेत् तस्य फलं प्राप्यते। सर्वेपि मौनिनः न भवन्ति, किन्तु शास्त्रेषु या एका विशिष्टा मर्यादा प्रदत्ता वर्तते। कश्चित् जनः तादृशः वर्तते यः गोसेवां करोति, कश्चित् जनः तादृशः वर्तते यः पदयात्रां करोति, कश्चित् जनः तादृशः वर्तते यः अनाथानां बालकानां वृद्धानां सेवां करोति, कश्चित् दानं ददाति, कश्चित् व्रतं करोति, कश्चित् चातुर्मासे एकस्मिन् स्थाने स्थिरो भूत्वा स्वाध्यायं करोति। किन्तु एतत् सर्वं सातत्येन भवति, नैरन्तर्येण भवति, अनवरततया भवति चेत् तस्य फलम् अनुभूयते। एकस्य दिवसस्य इदं कार्यं नास्ति। यदि भवन्तः वक्ष्यन्ति भो गुरो अस्माभिस्तु अद्य प्रातःकालात् आरभ्य रात्रिकालपर्यन्तं मौनं धृतं, किन्तु अनुभूतिः न सञ्जाता। एकेन दिवसेन आम्रवृक्षे आम्रफलानि न आगच्छन्ति। अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते इति भगवान् कथयति। यदा अर्जुन उक्तवान् चञ्चलं हि मनः कृष्ण प्रमाथि बलवत् दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। तर्हि भगवता उक्तम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। तर्हि एकस्य दिवसस्य अभ्यासः नास्ति। कुमारसम्भवे महाकवि कालिदासः अपि कथयति यत् भगवान् शङ्करः एकवारमेव वदति, पार्वती झटिति तद् स्वीकरोति, एवं च तस्य मनसि तद्ज्ञानं स्थिरं भवति। किमर्थम्? प्रपेदिरे प्राक्तन जन्म विद्या, पूर्वं दत्ता तु या विद्या। पूर्वजन्मनाम् अभ्यासः अस्ति चेत्
एकवारमेव श्रुत्वा ज्ञानं स्थिरं भवति। बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। बहुनां जन्मनां ज्ञानं यदा सञ्चितं भवति, बहुनां जन्मनां पुण्यं यदा सञ्चितं भवति, तदानीं जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। पूर्वं दत्ता तु या विद्या प्रपेदिरे प्राक्तन जन्म विद्या। एवं प्रकारेण बहूनां जन्मनां पुण्यसञ्चयः भवति, अध्यात्ममार्गस्य अनुभवः भवति चेत् एकवारं केवलं स्थिरासनेन यदि मनुष्यः उपविशति चेत् काचित् विशिष्टा अनुभूतिः तस्मिन् समये भवितुमर्हति। एकेन दिवसेन न भवति। यदि एकेन दिवसेनापि भवति चेदपि विचारः कर्तव्यः यदि इदम् एकस्यैव दिवसस्य नास्ति, अत्र अन्येषां विगतजन्मनां बहूनां वर्षाणामपि योगदानं स्यात्, यथा औदार्यं वंशपुण्येन उक्तं वर्तते। कश्चित् मनुष्यः औदार्यभावं धारयति, तस्मिन् बहु औदार्यं वर्तते, सर्वेभ्यः सर्वं ददाति, कुत्रचिदपि मोहः नास्ति, अपरिग्रहवृत्तिः वर्तते चेत् औदार्यं वंशपुण्येन तस्य जन्म यस्मिन् वंशे जातः वर्तते तस्मिन् वंशेऽपि अन्ये पूर्वजाः अपि उदारचित्ताः आसन्, अतः फलस्वरूपेण त्वयापि औदार्यं प्राप्तम्। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये, यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः। मां तत्त्वतः कश्चिद् वेत्ति, किन्तु परमात्मा यस्मिन् कृपां वर्षति, यस्मिन् विभोः अनुग्रहः भवति, यमेवैष वृणुते सतेन लभ्यः। उपनिषदि यथा उक्तं वर्तते, परमात्मा यस्य वर्णं चयनं करोति, परमात्मा विचारयति यद् अयं मां जानीयात् स एव ज्ञातुं शक्नोति। तर्हि श्रुत्वा श्रुत्वा तु सर्वेषां मनसि कदाचित् विचारः आगच्छति यद् मयापि प्रतिदिनम् एकस्मिन् समये मौनं धर्तव्यमस्ति, किन्तु यावत्कालपर्यन्तं परमात्मा तस्य चयनं न करोति यद् अयं मौने प्रतिदिनं तिष्ठेत्, तावत्कालपर्यन्तम् अस्माकं तत् सातत्यं न भविष्यति। अद्य नियमः गृहीतः, कदाचित् श्वः अपि नियमः पालितः, परश्वः पुनः विचारितं, न इदानीम् अन्यस्मिन् समये करिष्यामि, इदानीं एतत् कार्यमस्ति तदादौ सम्पादयामि। प्रतिदिनस्य अभ्यासः आवश्यकः। प्रतिदिनं यदि मनुष्यः यत्नशीलः भवति, प्रयत्नशीलः भवति, सातत्येन नियमं पालयति चेत् भवितुमर्हति। अतः पुराकाले सन्ध्यावन्दनस्यापि एकः निश्चितः समयः आसीत्। अतः एव स्मृतिपरम्परायाम् उक्तं वर्तते यदुत्तमा तारकोपेता, मध्यमा लुप्ततारका, अधमा सूर्यसहिता, प्रातः सन्ध्या त्रिधा मता। कालः दर्शितः, अस्माभिः माला कर्तव्या अस्ति, जपः कर्तव्यः अस्ति चेदपि तस्य एकः नियमः वर्तते। देशकालौ संकीर्त्य इति कर्मकाण्डे कर्मकाण्डिनः वदन्ति। देशः अर्थात् स्थानमपि एकं भवतु, कालः अपि एकः एव भवतु, अर्थात् यस्मिन् समये नाम यस्मिन् तस्मिन्नेव समये इति कृत्वा देशकालौ संकीर्त्य पश्चादागच्छति अस्माकम् अस्तित्वम्। स्थानमपि निर्धारितं भवतु, यावत् शक्यमस्ति तावत्, अन्यथा अस्माभिः यत्र स्थीयते, यस्मिन् कस्मिन्नपि स्थाने स्थीयते, किन्तु एतस्मिन् समये तु स्थीयते एव। एवं प्रकारेण यदि मनुष्यः सातत्येन तत्कार्यं सदा सर्वदा करोति, तत्कार्यं फलपूर्णं भवति, फलं जनयति। अतः अत्र उक्तं विलाप्याखंड भावेन तूष्णीं भव सदा मुने। हे मुने तूष्णीं भव। मनुष्यः बाल्यावस्थायां यदा कदाचित् सार्धद्विवर्षात्मकः वा त्रिवर्षात्मकः भवति तावत् कालपर्यन्तं शिक्षणीयं भवति यदिदं वक्तव्यम्, एवम् इदं जलमस्ति, इयं रोटिका अस्ति, इदं पुष्पमस्ति, अयं खगः अस्ति इति सर्वेपि गृहे ये ज्येष्ठाः भवन्ति ते मिलित्वा बालकं पाठयन्ति यत् त्वया इदं वक्तव्यम्, इदं वक्तव्यम्
तर्हि मया वक्तव्यमस्ति इति ज्ञानं सार्धद्विवर्षात्मकः वा त्रिवर्षात्मकः बालः जीवः भवति, तदानीं सः जानाति, पठति। किन्तु किं वक्तव्यमस्ति, कदा वक्तव्यमस्ति, कुत्र वक्तव्यमस्ति, केन सह वक्तव्यमस्ति, कदा मौनेन स्थातव्यमस्ति इति ज्ञाने पुनः जीवनं सम्पूर्णं गच्छति। किन्तु तथापि ज्ञानम् आगच्छेत् वा नागच्छेत्। मौनान् मूकः प्रवचनपटुर्वाचुलो जल्पको वा राजर्षि भर्तृहरि अपि नीतिशतके कथयति, सेवा धर्म परमगहनो योगिनामप्यगम्यः। तर्हि समये समये मौनमपि धर्तव्यमस्ति। यथा समये समये वक्तव्यमस्ति तथा समये समये मौनमपि धर्तव्यमस्ति। किन्तु तद् न शिक्षणीयं भवति यदत्र त्वया वक्तव्यमस्ति, तत्तु प्रायः वयं वदामः एव, किन्तु अत्र न वक्तव्यम्, अत्र मौनेन स्थातव्यम्। एतादृशः विवेकः सर्वेषु न भवति। अतः भगवत्पादाः कथयन्ति, यदि त्वया ज्ञानं सम्प्राप्तव्यमस्ति, यदि त्वया घटाकाशात् महाकाशं प्रति यात्रा कर्तव्या अस्ति, यदि जीवात्मा परमात्मनः सम्पर्कं कुर्यात् तथा त्वम् इच्छसि चेत् अखण्डभावेन विलाप्याखण्डभावेन अयं जीवात्मा परमात्मनि विलीनः भवेत्, तथा तेन प्रकारेण मौनं धृत्वा मौनं स्वीकृत्य त्वया स्थातव्यं भविष्यति। अतः कदाचित् श्रुत्वा श्रुत्वा पठित्वा पठित्वा यद् ज्ञानं न भवति तद् ज्ञानं मौने स्थित्वा स्थित्वा भवितुमर्हति। पठित्वा न भवति इति कथनस्य तात्पर्यं न, श्रुत्वा ज्ञानं न भवति इति तात्पर्यं न, किन्तु यथा यथा मनुष्य ज्ञानं प्राप्नोति तथा तथा सः तूष्णीं भवति, मौनं प्रति गच्छति, मौनं प्रति गच्छति। ज्ञानिनः अधिकं न वदन्ति, अस्माकम् अनुभवः वर्तते। यथा यथा सः परिपक्वः भवति, ज्ञानी भवति वा वदति चेत् शास्त्रस्यैव चर्चां करोति, मिथ्यालापं न करोति, प्रलापं न करोति, न जल्पति, अपितु वदति, महत्वपूर्णं वाक्यं वदति, शास्त्रोचितं वचनं वदति। एवं प्रकारेण तस्य वाणी अपि प्रवृत्ता वर्तते। न वदति चेत् मौनमपि ज्ञानं जनयति, वदति चेत् वचनेनापि ज्ञानम् एव समुत्पन्नं भवति। अर्थात् ज्ञानपूर्णं भाषणं व्याख्यानं प्रवचनं वा ज्ञानपूर्णं मौनम्, आदर्शमौनं ज्ञानपूर्णं। तर्हि एवं प्रकारेण अत्र भगवत्पादैः पुनरेकवारं सम्बोधिताः वयम्। अस्माभिः इदमपि ज्ञेयं वर्तते यत् कदा वक्तव्यं कदा न वक्तव्यम्। एवं च इदमपि अस्माभिः प्राप्तव्यं ज्ञानं यत् कदाचित् कदाचित् मौनेनापि भाव्यम्। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः पुनः अत्रैव विरमति। द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।